दिशन्तु मे देव सदा त्वदीया दया तरंगानुचराः कटाक्षाः श्रोत्रेषु पुंसाम् अमृतम् शरन्ति सरस्वतीं संश्रितकामधेनुं। श्री गुरुभ्यो नमः। वंदे संस्कृत मातरम्। शुभ सायं सर्वेषां। गत शुक्रवासर बुधवासरे वयम् अत्र अस्मिन् घट्टे स्थगितवन्तः प्रायः पूर्वतनमिति मन्ये। कौमुदिकायाः हस्ते नागमुद्रिका नागमुद्रा सहितम् अङ्गुलीयकम् अस्ति। तत्र पुनरेकवारं किञ्चित् पृष्ठभागं गत्वा वदामि। अत्र कोऽपि पृष्टवान् अत्र सनाथ इति अस्ति खलु, तस्य विषये कोऽपि पृष्टवान् अस्ति। अस्तु, तद् एकवारम् उक्त्वा अनन्तरम् अग्रे गच्छामः। अहो बकुलावलिका सखी, देव्या इदं शिल्पी सकाशात् आनीतं सर्पमुद्रासनाथम् अङ्गुलीयकं स्निग्धं निध्यायन्ति तव उपालम्भे पतितास्मि। एषा वदति कौमुदिका, सखी देव्या धारिण्या इदम् इदम् इत्युक्ते अङ्गुलीयकं शिल्पी सकाशात् आनीतं। शिल्पी इत्युक्ते अत्र स्वर्णकार, शिल्पी इत्युक्ते स्वर्णकारः। तस्य सकाशात् तेन स्वीकृत्य आनीतं सर्पमुद्रा सनाथम् इत्युक्ते युक्तम् इति, तावदेव सर्पमुद्रा युक्तम् इत्युक्ते अङ्गुलीयकस्य उपरि सर्पमुद्रा अतीव रमणीयतया तस्य तत्र कार्यं कृतं, स्वर्णकार्यं कृतं। तदेव स्निग्धं ध्यायन्ति, तत्रैव मनः अतीव अत्यन्तसुन्दरवस्तु यदा पश्यामः मनः तत्रैव भवति खलु, तदेव पश्यन्ति स्निग्धं निध्यायन्ति। तव उपालम्भे पतितास्मि, तव उपालम्भे पतितास्मि इत्युक्ते अहं तव निन्दनस्य विषयः, ऐ बिकेम् अ मेटर् आफ् युवर् अक्युसेशन् इति सा वदति। अनन्तरं बकुलावलिका विलोक्य सापि अङ्गुलीयकं पश्यति, अनन्तरं वदति स्थाने खलु सज्जति दृष्टिः, सत्यं तत्र भवत्या यद् कृतं तद् अत्यन्तम् उचितं, यतः स्थाने खलु सज्जति दृष्टिः इत्युक्ते भवत्याः दृष्टिः अङ्गुलीयके अस्ति खलु, तस्य कारणं निश्चयेन अस्ति, अतः एव इट्स् वेरि अप्राप्रियेट् इति तम् अर्थं ददाति। अनेन अङ्गुलीयकेन उद्भिन्नकिरणकेसरेण कुसुमिता इव प्रतिभाति, भवत्याः हस्तः अपि तेन अङ्गुलीयकस्य किरणेन तदपि एवम् अतीव उद्भिन्नकिरणकेसरेण कुसुमितैव ते अग्रहस्तः प्रतिभाति इति वदति सा। इत्युक्ते भवत्याः हस्ते एतद् अङ्गुलीयकम् अस्ति, तस्य उद्भिन्न ततः निर्गच्छन्तः किरणाः तत् तेन हस्तः अपि हस्ते पुष्पं यदि अस्ति तथा एव भासते। हला क्व प्रस्थितासि, कौमुदी बकुलावलिका कौमुदिकां पृच्छति, यतः सा तस्याः तु कारणं ज्ञातं, सा शिल्पी सकाशात् अङ्गुलीयकं स्वीकृत्य धारिण्याः समीपं गच्छन्ती अस्ति, अतः एषा बकुलावलिकां पृच्छति। हला इत्युक्ते सखी, क्व प्रस्थितासि, कुत्र गच्छन्ती अस्ति, प्रस्थितासि तद्दिने उक्तवती त्वम् इति सहजतया वयं वदामः खलु, त्वं कुत्र गच्छसि इति। देव्या वचनेन नाट्याचार्यम् आर्यगणदासम् उपदेशग्रहणे कीदृशी मालविका इति प्रष्टुं सा वदति, अहं नाट्याचार्यः गणदासः अस्ति खलु तस्य समीपं गच्छामि, धारिणी माम् आज्ञापितवती, मालविका तस्य समीपं नृत्यं शिक्षन्ती अस्ति,
अतः कथम अस्ति तस्याः उपदेशग्रहणे कीदृशी उपदेश इत्युक्ते आचार्यस्य पाठ्यं भवति सः प्रतिदिनं पाठयति तद् एषा कथं स्वीकरोति अतीव चतुरमतिः वा अथवा किमपि सः यद्वदति तद् एषा न करोति वा किमपि तस्याः प्रोग्रेस् कथम् अस्ति इति दृष्ट्वा आगच्छतु इति धारिणी देवी माम् आज्ञापितवती अतः गणदासं प्रष्टुम् अहं गच्छामि इति वदति अनन्तरम् अत्र पश्यन्तु अन्यां दृष्ट्वा इत्युक्ते कौमुदिकां दृष्ट्वा कुलावलिकां दृष्ट्वा हला कौमुदिके क्षम्यताम् सखी ईदृशव्यापारेण असन्निहितापि दृष्टा किल सा भर्त्रा एतत् अतीव सहजतया वयं वदामः खलु हेरम् पालिटिक्स् इति तयोः मध्ये अतीव सहजतया तेषां राजप्रासादे याः घटनाः भवन्ति तस्मिन् विषये सेवकवर्गः कथं प्रतिक्रियां करोति इति इदानीं कौमुदिका पृच्छति सखी ईदृशव्यापारेण असन्निहिता अपि दृष्टा खलु सा भर्त्रा इति इत्युक्ते सा इत्युक्ते अत्र मालविका यतः पूर्वतनवाक्ये मालविकायाः नृत्याभ्यासः कथम् अस्ति इति प्रष्टुं गणदाससमीपं गच्छामि इति सा उक्तवती एषा पृच्छति ईदृशव्यापारेण इत्युक्ते प्रायः तेन वाक्येन किं ज्ञायते इत्युक्ते मालविका मालविकां सर्वे द्रष्टुं न शक्नुवन्ति सा एक केवलं धारिण्याः अन्तःपुरे किञ्चित् गुप्तरूपेण तत्र स्थापिता इति ईदृशव्यापारेण असन्निहितापि असन्निहिता सन्निहिता इत्युक्ते समीपे स्थिता इति असन्निहिता इत्युक्ते किञ्चित् दृष्टिपथदूरे कृता अपि दृष्टा किल सा भर्त्रा दृष्टा सा भर्ता इत्युक्ते कः अग्निमित्रः महाराज्ञी तु बहु प्रयत्नं कृतवती मालविकां महाराजस्य दृष्टिपथं न आनेतुं तथापि महाराजः तां दृष्टवान् खलु कथम् इति एषा पृच्छति तदा बकुलावलिका वदति आम् देव्याः पार्श्वगतो असौ जनः चित्रे दृष्टः सा वदति साक्षात् महाराजः मालविकां न दृष्टवान् देव्याः पार्श्वगतः तत्र अग्रे अग्रिमवाक्ये भवति देव्याः पार्श्वे मालविका आसीत् असौ जनः इत्युक्ते एषा मालविका तत् नाटकीय एतत् इडियोमेटिक् एक्स्प्रेशन् तादृशनाटके तादृशवाक्यानि भवन्ति पार्श्वगतः देव्याः धारिण्याः पार्श्वे एषा आसीत् चित्रे दृष्टः केवलं महाराजः मालविकां चित्रे दृष्टवान् इति वदति अत्र वाक्यानि कर्मणि प्रयोगे सन्ति पश्यन्तु अत्र दृष्टा किल सा भर्त्रा अत्रापि तथैव ये असौ जनः चित्रे दृष्टः इति वदति तस्याः कुतूहलं भवति कुतूहलः भवति कौमुदिका कथमिव एवं वा कथं चित्रे दृष्टा सा इति पृच्छति तदा बकुलावलिका वदति शृणु चित्रशालां गता देवी प्रत्यग्रवर्णरागं चित्रलेखम् आचार्यस्य अवलोकयन्ति तिष्ठति तस्मिन्नन्तरे भर्ता उपस्थितः पुनरेकवारं वदामि चित्रशालां गता देवी प्रत्यग्रवर्णरागं चित्रलेखम् आचार्यस्य अवलोकयन्ति तिष्ठति तस्मिन्नन्तरे भर्ता उपस्थितः धारिणी देवी चित्रशालां गता सङ्गीतशाला अस्ति चित्रशाला अस्ति तत्र एवं महाराज राजप्रासादे प्रत्येकस्य एकैकं विशालं भवनं भवति तत्र
प्रायः अन्तःपुरात् अनतिदूरे चित्रशाला इति अस्ति तत्र कलाकारः महादेव्याः धारिण्याः सपरिवारं तस्याः सख्याः सापि मध्ये अस्ति तादृशम् एकं चित्रं सः रचितवान् अस्ति ग्रुप् फोटो इति तथा तत्र प्रत्यग्रवर्णरागं प्रत्यग्र इत्युक्ते इतोपि तद् वर्णस्य वर्णरागम् इत्युक्ते तद् वर्ण तद् कलर् पेण्ट् प्रत्यग्र इत्युक्ते इतोपि इट्स् स्टिल् रा नूतनतया इदमिदानीं कृतम् इतोपि शुष्कं न जातं तादृशं चित्रलेखं सा प्रायः कलाकारम् उक्तवती मम सख्या सखीभिः सह एकं सुन्दरं वर्णचित्रं रचयतु इति सः रचितवान् अस्ति इदमिदानीं रचितं प्रत्यग्र इत्युक्ते नूतनम् इति प्रत्यग्रवर्णरागं चित्रलेखं चित्रलेखं यच्चित्रं रचितम् आचार्यस्य इत्युक्ते कलाकारस्य चित्राचार्यः नाट्याचार्यः यथा भवति तथा चित्राचार्यः तस्य अवलोकयन्ति प्रायः तस्मिन् सा अतीव आसक्त्या तमेव तत् चित्रं पश्यन्ती अस्ति सेल्फ् अड्मैरिङ्ग् हर् ओन् ब्यूटि वित् हर् रेटिन्यू चित्रम् अवलोकयन्ती तिष्ठति अवलोकयन्ती तत्र वर्तमानकृदन्तः अस्ति तस्मिन्नन्तरे इत्युक्ते तदा तस्मिन् समये भर्ता उपस्थितः भर्ता इत्युक्ते क्षम्यताम् अत्र विद्युत् समस्या आसीत् चित्रशालां गता देवी प्रत्यग्रवर्णरागं चित्रलेखम् आचार्यस्य अवलोकयन्ति तिष्ठति सा तत् तद् चित्रमेव अवलोकयन्ति पश्यन्ति तत्र तिष्ठति तस्मिन्नन्तरे भर्ता उपस्थितः यदा सा पश्यन्ती आसीत् तदा तस्याः भर्ता इत्युक्ते अग्निमित्रः राजा अग्निमित्रः तत्र उपस्थितः सः तत्र आगतः एतस्याः कुतूहलः ततस्ततः इति पृच्छति ततश्च उपचारानन्तरम् एकासनोपविष्टेन भर्त्रा चित्रगताया देव्याः परिजनमध्यगताम् आसन्नतरां तां प्रेक्ष्य देवी पृष्टा ततः च ततः अनन्तरम् उपचारानन्तरं तस्याः किञ्चित् आदरः महाराजः आगच्छति अतः एषा किं तस्मै किमपि आदरातिशयं करोति एकासनोपविष्टेन इत्युक्ते धारिण्या सह तत्रैव तया सह एव उपविशति एकस्मिन् एव आसने प्रायः सुखासने भर्त्रा इत्युक्ते अग्निमित्रेण चित्रगतायाः देव्याः परिजनमध्यगतं देव्याः धारिण्याः परिजन इत्युक्ते सेविकाः सेवकाः अथवा सेविकाः परिजनमध्यगताम् आसन्नतराम् आसन्नतराम् इत्युक्ते अतीव समीपे या आसीत् तां प्रेक्ष्य देवी पृष्टा पुनः अत्रापि शी वाज् आस्क्ड् इति पश्यतु कालिदासस्य चित्रकलायां या परिणतिः आसीत् तद् अत्र ज्ञायते यतः कविः किं करोति तस्य प्रतिभां नाटके वा काव्ये पात्रेषु तस्य एतद् आरोपं करोति तत् चित्रं कथम् आसीत् अत्यन्तं सहजम् आसीत् यथा धारिणी इदानीं फोटोग्राफी अस्ति अतीव स चित्रकारः पूर्वतनचित्रकारः इदानीं राजा रविवर्मा अन्ये बहवः सन्ति तादृशाः मैसूरुप्रासादे राजप्रासादे अपि अस्ति जगन्मोहन पालेस् इति अस्ति तत्रत्य चित्रकलां यदि वयं पश्यामः भित्तौ सो मेनि ब्यूटिफुल् पेण्टिङ्ग्स् आन् द वाल् लैक् दसरा जम्बूसवारि तत्सर्वं जीवन्त व्यक्तिनः इव व्यक्तयः इव दृश्यन्ते जनाः तत्र मार्गे शोभायात्रां कुर्वन्तः सन्ति एकैकः अपि यदा इदानीं भावचित्रं स्वीकुर्मः तथैव तेषां किन्तु चित्रकारः स्वहस्तेन तादृशं चित्रं रचितवान् अस्ति अत्रापि तस्य शिल्पकारस्य प्रतिभा तथा अस्ति
तत्र धारिणी अस्ति धारिण्याः पार्श्वे आसन्नतराम् इत्युक्ते अतीव समीपे अस्ति परिजनमध्यगतां बह्व्यः सेविकाः सन्ति तत्र किन्तु धारिण्याः अतीव समीपे या अस्ति तां प्रेक्ष्य देवी पृष्टा महाराजः देवीं धारिणीं पृष्टवान् किमिव एषा पृच्छति सहजकुतूहलः तत् यथा सा वदति एतस्याः अग्रे किं जातम् अनन्तरं किम् इति अत्र पाठान्तरः अपि अस्ति कुत्रचित् अपूर्व अपूर्वेयं दारिका इति अस्ति प्रायः तद् इतोपि सम्यक् अस्ति इति मन्ये अहम् अपूर्वरूपेयं दारिका तवासन्न लिखिता किं नामधेया इति अपूर्वा इयम् इत्युक्ते तत्र श्लेषार्थः भवति अपूर्वा न पूर्वा इत्युक्ते पूर्वम् एषा न दृष्टा मया इति महाराजः तस्य डिग्निटि अस्ति तथा सः निस्सङ्कोचं तथा न पृच्छति एषा का इति तथा अतः अत्र रूपा इति नास्ति चेदपि अत्यन्तं सुन्दरमेव भवति अपूर्वायं दारिका दारिका इत्युक्ते कन्या सा तु इदानीं प्रायः मालविकायाः यदा एतद् माल अग्निमित्रस्य प्रायः उपचत्वारिंशत् वर्षीयः हिस् नियरिङ्ग् 40 इयर्स् अस्माकं नायिका मालविका प्रायः अर्धवर्षीया विंशतिवर्षीया दारिका इति अत एव तादृश पदप्रयोगः अपूर्वायं दारिका अथवा आसन्न लिखिता चित्रे भवत्याः अत्यन्तसमीपे तस्याः एतद् चित्रं लिखितमस्ति किं नामधेया इति महाराजः कुतूहलेन पृच्छति आकृतिवि एषा वदति कौमुदिका आकृतिविशेषेषु आदरः पदं करोति आकृतिविशेषः एतदपि कालिदासस्य एव वेरि वेरि स्पेशल् वर्ड् विच् कालिदास हेस् यूस्ड् इवन् इन् अभिज्ञानशाकुन्तलम् आकृतिविशेषः इत्युक्ते अत्यन्तसुन्दर सुन्दर आकृतिः अथवा सुन्दरशरीरः किन्तु एतत् अन्यत्रापि योजयितुं शक्यते आकृतिविशेषेषु आदरः पदं करोति इत्युक्ते वयं वदामः अ थिङ्ग् आफ् ब्यूटि इस् जाय् फार् एवर् इति इट् डिसर्व्स् इट् कमाण्ड्स् रेस्पेक्ट् आकृतिविशेषेषु आदरः पदं करोति एतत्तु अतीव सहजं तत्र आश्चर्यं किं यत् सुन्दर वस्तु अथवा सुन्दरं यत्किमपि पश्यामः तद् अस्माकम् आदरपात्रं भवति खलु इति कौमुदिका वदति ततस्ततः अस्तु तत्र किं कः विशेषः आकृतिविशेषेषु आदरः पदं करोति अत्यन्तसुन्दर वस्तूनि आदरपात्राणि भवन्ति अतः एव अत्र प्रायः मालविकायाम् अग्निमित्रः आसक्तः इति ततस्ततः तदनन्तरं किं जातं बकुलावलिका वदति ततः ततो अवधीरितवचनो भर्ता शङ्कितो देवीं पुनः पुनः निर्बन्धितुं प्रवृत्तः ततो यावद्देवी न कथयति ततः कुमार्या वसुलक्ष्म्या आख्यातम् आर्यपुत्रा एषा मालविका इति ततः अनन्तरम् अवधीरितवचनः भर्ता अवधीरण इत्युक्ते इग्नोरिङ्ग् अवधीरितवचनः भर्ता भर्ता इत्युक्ते अग्निमित्रः अवधीरितवचनः तद्विशेषणं भर्तुः विशेषणम् अवधीरितवचनः तस्य वचनम् अत्यन्त न परिगणितं भर्ता द किङ्ग् हूस् वर्ड्स् वर् इग्नोर्ड् तथा हस्तस्य अर्थः शङ्कितः तस्य पुनः शङ्का जाता किमर्थं देवी तस्याः नाम न वदति इति पुनः पुनः निर्बन्धितुं प्रवृत्तः आग्रहं कर्तुं पुनः पुनः वदतु देवी का सा कन्यका इति निर्बन्धः इत्युक्ते पुनः पुनः प्रश्नं करोति ततः यावद् देवी न कथयति
यदा सः राजा पुनः पुनः पृष्टवान् तथापि देवी तस्याः मनसि यदा एषा पूर्वा इति पदं प्रयोगं करोति तदा एव धारिण्याः मनसि अपूर्वा इत्युक्ते वंडरफुल इत्यपि अर्थः भवति पूर्वं न दृष्टा इत्यपि एकम् अस्ति अत्यन्तं रमणीयम् इत्यपि अस्ति सा तम् अर्थं स्वीकरोति ओहो पत्युः मनसि एतस्याः विषये आसक्तिः अस्ति इति अतः यावत् देवी न कथयति सा किमपि न वदति ततः तत्रैव तस्याः पुत्री कुत्रचित् पुत्री इति अस्ति कुत्रचित् अनुजा इत्यपि अस्ति किन्तु पुत्री वसु वसुमित्रः पुत्रः वसुलक्ष्मी पुत्री तदेव सम्यक् युज्यते कुमार्या वसुलक्ष्म्या आख्यातम् आख्यातम् इत्युक्ते उक्तम् किमिति आर्यपुत्र तत्र आर्य इत्यपि अस्ति पाठान्तरे आर्य इत्युक्ते पितुः सम्बोधनं भवति आर्य एषा मालविका इति आर्यपुत्र इत्यपि युज्यते तत्र नाटके एतत् सर्वं तथा दोषः दोषाय न भवति आर्यपुत्र एषा मालविका इति पश्यतु सा बाला बालानां स्वभावः कः सामान्यतः वयं पश दृष्टवन्तः कमपि न वदतु इति यदा वदामः ते निश्चयेन वदन्ति एव यः कोऽपि आगच्छति चेत् अहं गृहे नास्मि इति वदतु इति बालं वदतु यदा सः व्यक्तिः आगच्छति सः साक्षात् तथैव वदति मम पिता कथितवान् अस्ति अहं गृहे नास्मि इति बालानां सहजस्वभावः चापल्यम् अस्ति अतः एषा वसुलक्ष्मी किं करोति तत्रैव प्रायः क्रीडन्ती आसीत् सा यदा पिता पुनः पुनः मातरं पृच्छति का सा बाला इति कन्या इति पृच्छति सा वदति आर्यपुत्र एषा मालविका इति महाराजस्य महान् सन्तोषः भवति तस्याः नाम अपि ज्ञातम् इति एषा कौमुदिका वदति सदृशं खलु बालभावस्य सत्यं तत्र किं बालाः एवमेव कुर्वन्ति ततः परं कथया अनन्तरं किं जातं वदतु इति पृच्छति तदा सा वदति बकुलावलिका किमन्यत् साम्प्रतं सविशेषं मालविका भर्तृदर्शनपथात् रक्षते किं किं पृच्छति किम् अन्यत् तत्र किं वदामि साम्प्रतम् इत्युक्ते इदानीं सविशेषं मालविका भर्तृदर्शनपथाद् रक्षते मालविका धारिण्या देव्या धारिण्या भर्तृदर्शनपथात् दर्शनपथम् इत्युक्ते शी हेज़् बीन् केप्ट् औट् आफ् हिस् विजन् इति रक्ष्यते धारिण्याः मनसि इदानीं निश्चयः जातः अग्निमित्रः तस्याम् अनुरक्तः इति अतः सा यथा कथञ्चित् प्रयत्नं कृत्वा महाराजः यथा मालविकां न पश्येत् तादृशीं व्यवस्थां कृत्वा अत्यन्तजागरूकतया इत्युक्ते यथा सा दृष्टिगोचरा न भवति तथा कृता इति वदति हला अनुतिष्ठस्व आत्मनो नियोगम् एवमेव भवति किञ्चित् जन किं कुर्वन्ति प्रथमं सर्वं वदन्ति अनन्तरम् अयो मम किं मम तु बहूनि कार्याणि सन्ति अहं गच्छामि दिस् इस् अ वेरि यूजुवल् रिमार्क् आफ्टर् आल् द गासिप् हेस् बिन् डन् ऐ डोण्ट् वै शुड् ऐ बादर् ऐ हेव् नथिङ्ग् टु डू इन् दिस् लेट् मी कान्सन्ट्रेट् आन् मै वर्क् इति आफ्टर् एव्रिथिङ्ग् इस् डन् दे डू सो सेम् थिङ्ग् कौमुदिका इस् टेलिङ्ग् हला अनुतिष्ठस्व आत्मनो नियोगम् अस्तु हला इति सम्बोधनम् अनुतिष्ठस्व एतदपि अत्र स्वारस्यम् एतत् पदम् अत्यन्तं सुन्दरं पदम् अनुतिष्ठस्व इत्युक्ते नियोगम् इत्युक्ते कार्यम् आत्मनः नियोगम् अनुतिष्ठस्व आत्मनः यत् कार्यं करणीयम् अस्ति तत् करोतु अहमपि देव्या देव्या अङ्गुलीयकम् उपनेष्यामि अहमपि धारिण्याः अङ्गुलीयकं तत्र तस्याः
ताम तस्यै अर्पय समर्पयामि इति निष्क्रांता तत्र एक एतद् द्वावपि गच्छतः अनन्तरं बकुलावलिका करोति परिक्रम्य अवलोक्य तत्रैव रंगमञ्चे एक वारं सर्वत्र एक भ्रमणं करोति अनन्तरं यतः इदानीं तु जवनिका नास्ति सा रंगमञ्चे एव किञ्चित् कानिचन पदानि गत्वा पुनः एवम् अवलोकयति पश्यति इत्युक्ते तत्र किं ज्ञायते इदानीं सा संगीतशालां प्रविष्टा इति यतः प्रथमं सा स्वयं कथयति अहं संगीतशालां गच्छामि इति पूर्वम् उक्तवती आसीत् इदानीं तु कौमुदिका रंगमञ्चात् निष्क्रांता सा बकुलावलिका तत्रैव अस्ति यतः अग्रिमदृश्यस्य तत्र चित्रणं भवति अतः सा तत्रैव कानिचन पदानि प्रायः एक वर्तुलाकारेण एकवारं गत्वा अवलोक्य एष नाट्याचार्य आर्यगणदासः सङ्गीतशालायां निष्क्रामति एषः नाट्याचार्यः अत्र सर्वत्र विसर्गसन्देहे लोपः जातः एषः नाट्याचार्यः आर्यगणदासः पूज्यः गणदासः सङ्गीतशालायाः निष्क्रामति सः बहिः गच्छन् अस्ति प्रायः सः कुत्रापि गच्छति यावद् आत्मानं दर्शयामि तावति काले अहमपि शीघ्रं गत्वा तं मिलामि तस्य तं पश्यामि इति सा इति परिक्रामति इत्युक्ते तस्य तत्र गच्छति परिक्रमणं निष्क्रमणम् एतादृशपदानि सहजतया नाटके भवन्ति प्रविश्य सा इत्युक्ते गणदासः सः आगच्छति रङ्गमञ्चम् सः स्वगतं वदति स्वगत इत्युक्ते हिस् टेलिङ्ग् हिम्सेल्फ् हिस् जस्ट् काण्टेम्प्लेटिङ्ग् अबौट् द आर्ट् दट् हि हेस् प्राक्टिस्ड् अण्ड् वित् प्रैड् सः एवं वदति कामं खलु सर्वस्य कुलविद्या बहुमता न पुनरस्माकं तु नाट्यं प्रति मिथ्यागौरवं सः गणदासः अत्यन्तश्रेष्ठः नाट्याचार्यः प्रायः कुलक्रमागतं नाट्यं तस्य पिता पितामहः प्रपितामहः प्रायः सर्वे नाट्याचार्याः सः एवं वदति कामं खलु सर्वस्य कुलविद्या बहुमता सर्वस्य सर्वेषां जनानां कुलविद्या इत्युक्ते कुलक्रमागता विद्या कामं खलु बहुमता कामम् इत्युक्ते अत्यन्तप्रियमेव भवति अत्र तत्र किं कारणं किमपि यदि वैद्यः वैद्यस्य पुत्रः वैद्यः भवति सः प्रीत्या एव वैद्यकीयं पठति तत्र कापि आश्चर्यं किमपि नास्ति प्रत्येकः जनः स्ववृत्तिं प्रीत्या एव करोति प्रीत्या करणीयमपि इत्युक्ते तस्मिन् विषये तस्य महान् आदरः भवति न पुनरस्माकं तु नाट्यं प्रति मिथ्यागौरवं तथापि अत्र अस्य भावः आशयः कः इत्युक्ते सर्वे स्ववृत्तिविषये आदरं प्रीतिं च प्रदर्शयन्ति एव कुलविद्या बहुमता कामं खलु सर्वस्य तत्र किमपि आश्चर्यं नास्ति किन्तु न पुनः अस्माकं तु नाट्यं प्रति मिथ्यागौरवम् इत्युक्ते यद् नाट्यम् इति अस्ति तत् सर्वस्मात् श्रेष्ठम् इति भावम् एतत् वाक्यं नाट्यं प्रति मिथ्यागौरवं नास्ति केवलं कोऽपि वदति ओहो नाट्यं पञ्चमवेदम् इति पञ्चमवेदः इति वदति इति केवलं तेन अहं तथा न वदामि अथवा कुलक्रमागता विद्या इति नाट्यविषये मम आदरः इति नास्ति कुतः तस्य कारणं वदति देवानामिदमामनन्ति मुनयः कान्तं क्रतुं चाक्षुषं रुद्रेणेदमुमा कृतव्यतिकरे स्वाङ्गे विभक्तं द्विधा त्रैगुण्योद्भवमत्र लोकचरितं
नानारसं दृश्यते नाट्यं भिन्नरुचेर्जनस्य बहुधाप्येकं समाराधनम्। नाट्य विषये एतत् अत्यन्तं गौरवास्पदम् अत्यन्तं रमणीयं पद्यं। पुनरेकवारं वदामि, देवानामिदमामनन्ति मुनयः कान्तं क्रतुं चाक्षुषं रुद्रेणेदमुमा करव्यतिकरे स्वांगे विभक्तं द्विधा त्रैगुण्योद्भवमत्र लोकचरितं नानारसं दृश्यते नाट्यं भिन्नरुचेर्जनस्य बहुधाप्येकं समाराधनम्। पदच्छेदं पठामि, देवानां इदं आमनन्ति मुनयः कान्तं क्रतुं चाक्षुषं रुद्रेण इदं उमाकृतव्यतिकरे स्वांगे विभक्तं द्विधा त्रैगुण्योद्भवं अत्र लोकचरितं नानारसं दृश्यते नाट्यं भिन्नरुचेः जनस्य बहुधा अपि एकं समाराधनं। बहुधाप्येकम् इति अस्ति, तत्र बहुधा अपि एकं समाराधनम्। एतत् पश्यामः, अन्वयं पश्यामः, मुनयः इदं देवानां कान्तं चाक्षुषं क्रतुं आमनन्ति। पुनरेकवारं वदामि, मुनयः इदं देवानां चाक्षुषं क्रतुं आमनन्ति। तदेकवाक्यं भवति। द्वितीये, रुद्रेण इदं उमाकृतव्यतिकरे स्वांगे द्विधा विभक्तं। रुद्रेण इदं उमाकृतव्यतिकरे स्वांगे द्विधा विभक्तं। अत्र त्रैगुण्योद्भवं नानारसं लोकचरितं दृश्यते। अत्र त्रैगुण्योद्भवं नानारसं लोकचरितं दृश्यते नाट्यं भिन्नरुचेः अपि जनस्य बहुधा एकं समाराधनम्। नाट्यं भिन्नरुचेः अपि जनस्य बहुधा एकं समाराधनम्। तद् अर्थं पश्यामः, अत्यन्तं रमणीयं पद्यमिदं। नाट्यवेद इति वदामः, नाट्यस्य नाट्यवेद वेदस्य आविष्कारः कथं कृतः इति मध्यमव्यायोग वेबिनार् मध्ये उक्तवती। सृष्टिकर्ता ब्रह्मा, ऋग्वेदात् पाठ्यं, सामवेदात् संगीतं संगीतं, यजुर्वेदात् अभिनयम्, अथर्ववेदात् वेदात् रसम्, एवं स्वीकृत्य पञ्चमं वेदं, पञ्चमवेद इति नाट्यवेदं कृतवान् इति तत्र भरतस्य नाट्यशास्त्रे तस्य नाट्यशास्त्रस्य उत्पत्तिः कथं जाता इति कथा श्रूयते। अत्र सः कालिदासः, तस्यापि नाट्यविषये अत्यन्तम् आदरः अस्ति तस्य। सः वदति, इदं मुनयः, इदम् इत्युक्ते नाट्यवेदं, मुनयः कान्तम् इत्युक्ते अत्यन्तं सुन्दरं, चाक्षुष देवानां कृते यद् आविष्कृतं, कान्तं क्रतुम् आमनन्ति। क्रतु इत्युक्ते यज्ञः, क्रतुः, क्रतुम् इत्युक्ते यज्ञं, चाक्षुषं यज्ञम् आमनन्ति। ते नाट्यवेदं कथं पश्यन्ति इत्युक्ते, चक्षुः इत्युक्ते एतत्, चाक्षुषम् इत्युक्ते नयनयोः यद् दृश्ये यद् रमणीयतां प्रतिपादयति, दृश्यस्य आनन्दं, दृश्य नयनेन्द्रियस्य आनन्दं जनयति,
तादृशं यज्ञं इति ते भावयन्ति देवाः एतद् भावयन्ति अत्र अन्य यज्ञानां अपेक्षया नाट्यवेदस्य इतोपि श्रेष्ठता अस्ति यतः तत्र कांतम् इति पदम् अस्ति खलु तद् रमणीयता इति अस्ति सामान्यतः यज्ञयागादिषु रमणीयता कुत्र भवति प्रायः यज्ञ होमः यज्ञः हवि समर्पणं तद् भवति तद् इट्स् अ सार्ट् आफ् सीरियस् अफेर् किन्तु नाट्यवेदः कथम् अस्ति कांतं क्रतुः इत्युक्ते अत्यन्त रमणीययज्ञः एषः कीदृशः यज्ञः चाक्षुषं यज्ञः यद् दृष्टिसुखं जनयति तादृशः यज्ञः इति मुनयः मुनयः इत्युक्ते ते ये नाट्यवेदे अत्यन्त ज्ञानिनः तेषां ऋषयः द्रष्टारः नाट्यशास्त्रस्य ये उत्पत्तिविषये जानन्ति ते देवानां कान्तं क्रतुम् इति आमनन्ति भावयन्ति एतस्य किं जातम् अनन्तरं रुद्रेण ईश्वरेण इदम् एतत् नाट्यवेदम् उमाकृतव्यतिकरे उमाकृत इत्युक्ते पार्वत्या व्यतिकरः इत्युक्ते अत्यन्तसामीप्येन इत्युक्ते पार्वत्याः पूर्वम् आरम्भश्लोके अपि अस्ति कान्ता सम्मिश्रदेहः इति पदं तत्र कालिदासः उपयुक्तवान् उमाकृतव्यतिकरे इत्युक्ते उमया युक्तशरीरे स्वाङ्गे द्विधा विभक्तम् एतत् नाट्यवेदः द्विधा इत्युक्ते विधद्वयेन द्विभागेन विभक्तं तत् एतत् कृतं विभागः कृतः अत्र अन्यत् किम् अस्ति त्रैगुण्योद्भवं सत्व रजो रजस्तमस् एवं त्रिगुणाः सन्ति त्रैगुण्योद्भवम् इत्युक्ते लोके यद्यदस्ति लोके सत्त्वगुणः अस्ति रजोगुणः अस्ति तमोगुणः अस्ति अतः एतत् सर्वम् अत्र नाट्ये अस्ति नानारसं शृङ्गारादि नवरसाः शृङ्गार हास्य करुण रौद्र वीर भयानक भीभत्स अद्भुत शान्त एवं नवरसाः अपि सन्ति अत्र लोकचरितम् अन्यत् किम् अस्ति यत् केवलं किमपि परलोकस्य विषयः अस्ति वा न लोके यत् सामान्यजनेषु यत् प्रचलति तादृशवस्तु तादृशकथा वस्तु एव अत्र भवति दृश्यते अत्र अस्ति अतः नाट्यं भिन्नरुचेः जनस्य तत्र जनानां लोको भिन्नरुचिः इति उक्तिः अस्ति जनानां रुचिः इत्युक्ते तेषाम् आसक्तिः इच्छा भिन्ना भवति एकः सङ्गीतम् इच्छति एकः अभिनयम् इच्छति एकः तत्र वेशभूषादिकम् इच्छति एकः भाषाप्रयोगम् इच्छति एवं भिन्नभिन्नकारणेन जनाः नाटकं द्रष्टुम् आगच्छन्ति अन्यः सर्वं दट् कम्प्लीट् पिक्चर् तत्र वाद्य आर्केस्ट्रा नटानां सर्वं सः आस्वादयति एवं बहुधा अपि एकं समाराधनम् एकं समाराधनम् इत्युक्ते सर्वेषां तृप्तिदायकं समाराधनम् इति वयं भोजनस्य विषये वदामः एतत् नयनयोः नयनानन्दं जनयति इति सः गणदासः नाट्यविषये एवं कीदृशम् अस्ति अत्यन्तं रमणीयम् अत्यन्तरमणीया विद्या एषा एतत् एवं सर्वेषां तृप्तिदायकम् इति सः वदति कालिदासः नाट्यविषये स्वगौरवम् एवं गणदासस्य वाक्यैः प्रकटयति अस्तु बकुलावलिका सः एवमेव मनसि नाट्यविषये सः वदन् अस्ति तदा बकुलावलिका तत्र आगच्छति आर्या वन्दे सा प्रणमति उपगम्य इत्युक्ते सा समीपम् आगत्य गणदासस्य समीपम् आगच्छति आर्या वन्दे आर्या इति सम्बोधनं पूज्य नमस्करोमि भद्रे चिरञ्जीव सः अपि यदा नमस्करोति कोऽपि तस्य आशीभिः तद् अनुग्रहः करणीयः
चिरंजीवा इति सः वदति। आर्या देवी पृच्छति सः तस्याः आगमन कारणम् इदानीं वदति। देवी पृच्छति देवी इत्युक्ते महाराज्ञः संबोधनं पूज्या इति सः जानाति देवी इति स्वामिनी गणदासं धारिणी देवी एव तत्र नाट्याचार्य रूपेण तत्र आयोजितवती अतः देवी पृच्छति महाराज्ञी धारिणी पृच्छति। अपि उपदेश ग्रहणे नाति क्लिश्नाति वह शिष्या मालविका इति अपि इति यदा वाक्यस्य आरंभे एवं भवति सः प्रश्नः भवति एवं भवति खलु इति प्रश्नः भवति। अपि उपदेश ग्रहणे वह शिष्या वह इत्युक्ते युष्माकं शिष्या मालविका उपदेश ग्रहणे भवान् यद् यद् उपदिशति तत् स्वीकरणे तत् पुनः तादृशमेव तस्य उपदेशस्य यथावत् करणे न अतिक्लिश्नाति भवन्तं पुनः पुनः तदेव इदानीं मन्द शिष्याः भवन्ति खलु यद् आचार्येण उच्यते तदेव दशवारं शतवारं उच्यते चेदपि ते न गृह्णन्ति तादृशी नास्ति खलु। अपि उपदेशग्रहणे नाति क्लिश्नाति कष्टं न ददाति खलु भवत्याः युष्माकं शिष्या मालविका इति देवी पृष्टवती देव्याः वकुलावलिकायाः प्रश्नः न देवी पृच्छति इति वदति। गणदासस्य तु महान् सन्तोषः मालविकायाः विषये वक्तुं भद्रे विज्ञाप्यतां देवी परमनिपुणां मेधाविनी च इति वदतु देवीं वदतु विज्ञाप्यतां तत्र गत्वा निवेदयतु परमनिपुण अत्यन्तनिपुण परम अतीवनिपुण मेधाविनी च मेधा इत्युक्ते तस्याः ग्रहणशक्तिः अपि अत्यन्ततीक्ष्णा अस्ति किं बहुना सः वदति किं वदामि तस्याः विषये यद्यत् प्रयोगविषये भाविकम् उपदिश्यते मया तस्यै तत्तद्विशेषकरणात् प्रत्युपदिशतीव मे बाला यद्यत् प्रयोगविषये भाविकम् उपदिश्यते मया तस्यै तत्तद्विशेषकरणात् प्रत्युपदिशतीव मे बाला सः अत्यन्तं गर्वेण मालविकायाः विषये वदति। अत्र यत् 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 प्रयोगविषये भाविकम् उपदिश्यते मया तस्यै तत् तत् विशेषकरणात् प्रत्युपदिशति इव मे बाला अन्वयं पश्यामः प्रयोगविषये मया तस्यै यद्यत् भाविकम् उपदिश्यते प्रथमपदं प्रयोगविषये मया तस्यै यद्यद् भाविकम् उपदिश्यते तत्तत् बाला विशेषकरणात् मे प्रत्युपदिशति इव पुनः द्वितीयपादे पुनः वदामि तत्तत् बाला विशेषकरणात् मे प्रत्युपदिशति इव सः अत्यन्तसन्तुष्टः शिष्याः विषये सः अतः वदति मया इत्युक्ते सः गणदासः वदन्नस्ति मया गणदासेन तस्यै मालविकायै प्रयोगविषये यत् यद् भाविकम् उपदिश्यते भाविका इत्युक्ते तस्य टोटालिटी आफ् एक्स्प्रेशन् केवलं तद् वदामि ह्यः गत कक्षायां कोऽपि पृष्टवान् आसीत् चलितविषये पुनः तत् तादृशं तादृशः नृत्यप्रकारः यत्र शरीरस्य सर्वाणि अङ्गानि अङ्गानां तन्मयता आवश्यकी भवति तद्भाविक इति पदं तद् वदति मया तस्यै यत् यत् प्रयोगविषये भाविकम् उपदिश्यते यद्यत् सम्पूर्ण
उपदेशं नाट्यविषये अहं तस्यै ददामि तत्तत् विशेषकरणात् सा किं करोति बाला सा मालविका विशेषकरणात् इत्युक्ते सा किं करोति मया यत् पाठ्यते तत् अत्यन्त विशेषतया प्रत्युपदिशति इव सा किं करोति यद् अहं पाठयामि सा इतोपि उत्तमतया तत् कृत्वा प्रत्युपदिशति इव सा एव मां पुनः तस्य अन्य एवमपि कर्तुं शक्यते सम् मोर् इम्प्रोवैजेशन्स् अहं तु एकविधेन पाठयामि किन्तु सा बाला कियती निपुणा कियती मेधाविनी अस्ति इत्युक्ते सा पुनः मामेव नूतन विषयान् पाठयति इव अस्ति इति सः अत्यन्त गर्वेण शिष्याः विषयं वदति अनन्तरम् अत्र अन्यः अंशः गणनीयः आचार्यस्य शिष्या शिष्यविषये शिष्यादिच्छेत् पराजयम् इति अस्ति एका उक्तिः गणदासस्य मालविकायाः नैपुण्यविषये असूया ईर्ष्या नास्ति अत्यन्त निर्मत्सरेण सह तस्याः प्रशंसां करोति इत्युक्ते उत्तम आचार्यलक्षणमपि सः कालिदासः वदन् अस्ति सः कीदृशः भवति उत्तमः आचार्यः छात्रं यः उपदिशति छात्रः इतोपि उत्तमतया करोति चेत् तस्य मनः गर्वेण पूरितः भवति आहा एषः मामपि मदपेक्षया इतोपि उत्तमः अस्ति तस्य विषये सः धन्यः अहम् इति धन्यतां सः अनुभवति अतः अत्र गणदासः अपि मालविकायाः विषये तादृशीं भावनां प्रकटयति बकुलावलिका चिन्तयति आत्मगतम् इत्युक्ते सा मनसि एव अतिक्रामन्तीमिव इरावतीं प्रेक्ष्ये इरावती इत्युक्ते धारिण्या माल अग्निमित्रस्य द्वितीया भार्या द्वितीया पत्नी सा प्रायः धारिणी तु सा अपि ज्येष्ठा अस्ति पट्टमहिषी अस्ति वयसा अपि सा प्रौढा इरावती प्रायः सा तस्याः अपेक्षया इतोपि सा अवरा अनुजा लघुवयस्का अतिक्रामन्तीम् इव इरावतीं प्रेक्ष्ये सा मनसि एव चिन्तयति ओहो एतस्याः नैपुण्यं यदा आचार्यमुखात् शृणोमि इरावती अस्ति खलु अस्माकं द्वितीया राज्ञी ताम् अपि एषा शी औट्बीट्स् तस्याः नाट्ये तामपि एषा अतिक्रामन्ति इत्युक्ते शी एक्सेल्स् इति वदति अनन्तरम् अत्र अन्यदपि अस्ति प्रायः धारिणी तु सा वयसापि सा प्रौढा पट्टमहिषी अपि अतः प्रायः सेविकानां विषये तस्याः सा प्रीत्या व्यवहरति एषा इरावती सा अपि युवती अत्र स्यात् अतः तस्याः किञ्चित् दार्ष्ट्यं किञ्चित् सुन्दरी अपि स्यात् सा अतः सेविकानां विषये तादृशीं भावनां न प्रायः सा प्रकटितवती अतः एतासां मनसि सा अपि भावना स्यात् अतः ते किञ्चित् हर्षः एव तत्र तस्याः बकुलावलिकायाः अतः एवं वदति हा एतावत्पर्यन्तम् अतीव गर्विता आसीत् खलु भवती ओ पश्यतु इदानीं मालविका आगता अस्ति भवत्याः किमपि नास्ति इति मनसि एव तत् सा चिन्तयति अनन्तरं प्रकाशम् उच्चैः वदति कृतार्था इदानीं वः शिष्या कृतार्था धन्या इदानीं वः युष्माकं शिष्या मालविका कृतार्था धन्या यस्यां गुरुजनः एवं पश्यति
यस्याः विषये गुरोः एवं एवम् अस्ति भावना इत्युक्ते अत्यन्त उत्तमा शिष्या इति यदा गुरुः मुक्तकण्ठं प्रशंसां करोति सामान्यतः गुरवः प्रत्यक्षे गुरवः स्तुत्याः परोक्षे शिष्याः इति किमपि अस्ति सुभाषितमेकम् अस्ति इत्युक्ते शिष्यानां प्रशंसा साक्षात् न करणीयम् इति अस्ति मालविकायाः पुरतः गुरुः एवं न वदति किन्तु तस्याः विषये प्रशंसावाक्यं तु वदति खलु अतः एषा वदति यस्यां यस्याम् इत्युक्ते यस्यां शिष्यायां गुरुजनः गुरुः एवं तुष्यति एवं सन्तोषम् अनुभवति धन्या सा शिष्या निश्चयेन सा अत्यन्त भाग्यवती गणदासः वदति भद्रे तस्य इदानीं मालविकायाः विषये तस्य कुतूहलः अस्ति भद्रे तद्विधानाम् असुलभत्वात् पृच्छामि कुतो देव्याः तत् पात्रम् आनीतम् भद्रे इति बकुलावलिकां किञ्चित् यतः इदानीं सः किमपि किञ्चित् पर्सनल् मालविकायाः एतद् इच्छति खलु विषयम् अतः तद्विधानां तद्विधानाम् इत्युक्ते तादृशचतुरमतीं वन् हु हेस् बीन् लैक् दट् असुलभत्वात् इट्स् नाट् वेरि कामन् टु सी सच् टेलेण्टेड् डिसैपल् देर् फोर् पृच्छामि बिकास् आफ् हर् एक्स्पर्टीस् इन् डान्स् and beauty brain everything has been put together and that is Malavika ataha tadvidanam asulabhatvat it's very rare to be found iti tasya artha asulabhatvat etat bahu sarvatra samanyam nasti ataha prachami kutaha devyaha tat patram anitam tat patram patram ityukte tadrisham yogya योग्यव्यक्तिः इति देव्याः तत् पात्रं कुतः आनीतं कथं सा महाराज्ञाः समीपं दारिण्याः समीपं कथम् आगतवती इति पृच्छति तत्र स्थगयामः वा प्रश्नाः सन्ति चेत् पृच्छन्तु केवलं प्रश्नद्वयम् अस्ति प्लीज़ शेर् द पीपीटी इन् कोर्स् वित् दट् हेस् बीन् डन् Can you please mention the chandas of this verse? Kshamyatam. Tatra vaktavyam asi devanam idam amananti shardula vitridita chandaha. Anyat etad asit khalu etat prayoga, edyat prayoga vishaye. Saha arya chandaha, matra chandaha, purvatanam shardula vitriditam. Agra kinchita etat pashyamaha bakulavalikayaha vakyani. अनन्तरं स्थगयामः अस्ति देव्या वर्णावरो भ्राता वीरसेनो नाम सा बकुलावलिका गणदासं वदति कथं मालविका धारिण्याः अन्तःपुरं प्रविष्टा इति अस्ति देव्याः वर्णावरो भ्राता वीरसेनो नाम देवी धारिणी देवी अस्ति खलु तस्याः वर्णावरः इत्युक्ते अवरः इत्युक्ते नीचः इति नीचः इत्युक्ते धारिणी धारिण्याः प्रायः इति क्षत्रिया इति वदा चिन्तयामः चेत् पितुः अन्या नीचस्त्रियां जातः किन्तु सः भ्राता एव भवति खलु अनुजः वा अग्रजः वा वयोनुगुणं तादृशः एकः सहोदरः अस्ति प्रायः तद्दिनेषु एतत् सर्वं प्रचलितम् इदानीमपि प्रचलितम् एव सः अपि एकः सहोदरः धारिण्याः तस्य नाम वीरसेनः इति सः भर्त्रा अन्तपाल एतत् किञ्चित् एतत् करोमि न दृश्यते अतः सः भर्त्रा अन्तपालदुर्गे नर्मदातीरे स्थापितः भर्त्रा इत्युक्ते अग्निमित्रेण अन्तपालदुर्ग इति प्रायः दुर्गस्य नाम अपि भवति अथवा फ्रान्टियर् फोर्ट् इति
सीमा प्रदेशे भवति खलु तत्र नर्मदा तीरे नर्मदा नद्याः तीरे तद् दुर्गः आसीत् तत्र तस्य रक्षणार्थं अग्निमित्रेण एषः वीरसेनः तत्र रक्षक भटः न सः ही इज इन चार्ज ऑफ दैट फोर्ट स्थापितः तेन शिल्पाधिकारे योग्या इयं दारिका भगिन्या उपायनं प्रेषिता तद् पूर्वं कथाम् उक्तवती माधवसेना इति मालविकायाः भ्राता सः विदिशां प्रति आगच्छन्ति आसीत् मध्ये आक्रमणं जातं माधवसेनः बन्धितः जातः क्षम्यतां माधवसेनः अन्य मन्त्री तस्य मन्त्री तत् पुनः अग्रिमकक्षायां वदामि अस्तु कोऽपि प्रश्नः अस्ति चेत् एतद् समयः जातः अतः प्रश्नः अस्ति चेत् वदामि नो चेत् अस्तु तद् उक्तं मया शार्दूलविक्रीडितम् इति प्रायः अन्यः प्रश्नः नास्ति इति मन्ये अस्तु तर्हि अत्र स्थगयामः पुनः परश्वः पश्यामः कथं मालविका धारिण्याः अन्तःपुरं प्रविष्टा इति अत्र स्थगयामः अस्तु शान्तिमन्त्रम् सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति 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 अत्र अग्रिम कक्षायां पुनः एतद् पूर्वतनवाक्यं पुनरेकवारं पाठयित्वा मालविका कथं धारिण्याः अन्तःपुरम् आगता तत् किम् इति गणदासस्य प्रश्नस्य उत्तरं पश्यामः अस्तु शुभरात्रिः सर्वेषां परश्वः पुनर्मिलामः राम राम राम